देवासानि धर्माणि प्रथमान्यासं देहनाकं महिमानं सदन्त यत्र पूर्वे साभ्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसयसायिने नमो वयं वै श्रवणाय गुरुमहे समे कामाय कामकामाय वयं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोजं स्वराज्यं वैराज्यं पारमेष्ठं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायि स्यात् सार्वभौम सर्वायुषान्ताः परातात् पृथिव्यै समुद्रपर्यन्ताय एकराजिति त्रयप्रेष्ठो विहितो मरुतः परिवेष्टारो मरुतस्य वसन्तरे आविच्यतस्य कामप्रेष्ठे देवाः सदासदैः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ गगनगिरिदेवत्वम् आत्मत्वं दिव्यत्वं ज्ञानत्वं परमात्मानं दिवेशं मया। ॐ गगनगिरिदेवत्वम् आत्मत्वं दिव्यत्वं ज्ञानत्वं परमात्मानं दिवेशं मया। ॐ गगनगिरिदेवत्वम् आत्मत्वं दिव्यत्वं ज्ञानत्वं परमात्मानं दिवेशं मया। ॐ शान्ति शान्ति शान्ति। सद्गुरु परम पूज्य स्वामी गगनगिरि